पुरुषं जातमग्रतः तेन देवाय जन्ता साज्या ऋषयश्च आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं पवावाजस्य संगदे क्षीरेण स्नपयामि ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवावाजस्य संगदे क्षीरेण स्नपयामि ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवावाजस्य संगदे क्षीरेण स्नपयामि दधिक्रावर्णो अकारुषं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्रण आयुगं सितारिषत् रत्नास्नपयामि ॐ दधिक्रावर्णो अकारुषं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्रण आयुगं सितारिषत् रत्नास्नपयामि ॐ शुक्रमसि ज्योतिरसि तेजोसि देवो वत्सवितोत्पुनः पश्चिद्रेण पवित्रेण वतो सूर्यस्य रश्मिभिः आद्येन स्नापयामि ॐ शुक्रमसि ज्योतिरसि तेजोसि देवो वत्सवितोत्पुनः पश्यामि मधुवातारतायते मधुश्चरन्तोषधि मधुमत्पार्थिवजं व्रजः मधुधैर्यः सुनः पिता मधुमान्न वनस्पतिर्मधुमागुं हस्तु सूर्यः मार्गीर्गावो भवन्तु नः स्वाधुरिन्द्राय स्वहवेतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुं मधाभ्यः पुष्पायाश्च पुष्पिणीः बृहस्पतये मधुमागुं अदाभ्यः फलोदयामि बला पुष्पायाश्च पुष्पिणीः बृहस्पतये मधुमागुं अदाभ्यः ओम वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तुभारे सर्वाणि रूपाणि विदत्यधिकः नामानि तत्पादगण्यदास्ते मङ्गलं सच्चिदानन्दरूपाय जगन्मङ्गलधायिने अवतारस्वरूपाय श्रीगणेशाय नमो नमः महागणाधिदेवतायै नमो नमः द्वादशां नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां त्वामिहोपः पये श्रियं गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां त्वामिहोपः पये श्रियं गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां त्वामिहोपः पये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाभूतिं वाचस्तस्य मसीमहि कर्तमेन प्रजाभूत मयि सम्भव कर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीं आपसृजन्तु शिग्नानि चिद्गीतव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह त्वां माहजातवेदो लक्ष्मीं मनवघामिनीं ओनं ददाति यो साहेन्द्रेणा ब्राह्मणभारति श्रीगणेशनमः विष्णुदेवो ददाति साम्राज्यं बौद्धं वाराज्यं वैराज्यं पारमेश्वरं राज्यमहाराज्यमादिमस्मि मङ्गलं वेदविद्याय विद्याय परमात्मने सर्वलोकधरण्याय साधुरूपाय मङ्गलं हिरण्यपात्रमदोत्तमं ददाति मदव्यो साहेति वेदाद्ब्राह्मणोपहारति एकदेव यजमानः इष्टेजो ददाति जय बोलो गणेश महाराज की खाली बहुत मुझे
నారాయణపరం బ్రహ్మతత్వం నారాయణత్తరః నారాయణపరోజ్జాతాధ్యానం నారాయణద్దే మహానద్యం విశ్వాచ్యం విశ్వతో ముఖః స్వప్రతిష్ఠన్నాహారముగరత్కవిః ఓం తద్వాయుః ఓం తదాత్మా నమస్కారం గణాధిపాయ పూజితం మయా దేవా పరిపూర్ణం